शंभवे नमः शंभवे च शंभवे नमो नमः शंभवे च शंभवे च मयो भवे च शंभवे च मयो भवे मयो भवे च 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 नमो नमः मयो भवे च नमः मयो भव इति मयः भवे नमः शिवाय शिवाय नमस्ते नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय शिवाय शिवतराय शिवतराय शिवाय शिवाय शिवतराय शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमः शिवतराय शिवतराय च नमः शिवतरायेति शिवातराय नमस्ते दीक्षाय नमस्ते नमस्तीक्षाय पूर्वदिग्भागे इंद्रो देवता दक्षिणदिग्भागे यमो देवता यमप्रसाद पश्चिमदिग्भागे वरुणो देवता वरुणप्रसाद सर्वदिग्भागे ब्रह्मा देवता ब्राह्मण प्रसाद क्षयं मित्रोज्जयमस्तुते ओमेन समानं भवति सदाय पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति